नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुप्रचोदयात् दशकं मदिरिह कपिलोपदेशगुणसक्ता बन्धकृत्येष्वसक्ता स्वमृतकृदु वरुन्धे भक्तियोगस्तु शक्तिं महदनुगमलभ्या भक्तिदेवात्रसाध्या कपिलतनुरिति त्वं देवपूर्तिन्यगादीन् प्रकृतिमहदहङ्गाराश्च मात्राश्च भूतान्यपि हृदपि दशाक्षीपूरुष पञ्चविंशः इति विदितविभागो मुच्यते सौप्रकृत्या कपिलतनुरृदि त्वं देवहूकीन्य प्रकृतिगतगुणौघैर्नाज्यते दे पुरुषोऽयं यदि तु सजति कस्यां तद्गुणास्तं भजेरन् मदनुभजन तत्त्वालोचनैः साप्यपेयात् कपिलतनुरिति त्वं देवहूकेन विमलमदिरुपातैरासनादिर्मदङ्गम् गरुडसमधिरूढं दिव्यभूषायुधाङ्गम् रुचितुलितमालं शीलयेदानुवेलं कपिलदनुरितित्वं देवहुकेन मम गुणगणलीलाकर्णनैः कीर्तनाद्यैर्मयि सुरसरिदोखप्रख्यचित्तानुवृत्तिः भवति परमभक्तिसा हि मृत्योर्विजेत्री कपि न तनुरिति त्वं देवहूत्यैन्यगादी अहं बहुलहिंसा सञ्जिदार्थै कुटुम्बं प्रतिदिनमनुपुष्णन् स्त्रीचितो बाललानि विशति हि गृहसत्तो यादनामय्य भक्तः कविरतनुरिदि त्वं युवति युवतिजरखिन्नो जादबोधोऽप्यकाण्डे प्रसवगलितबोधः पीडयो बाल्यं पुनरपि बद मुह्यत्येव तारुण्यकाले कविरदनुहृदित्वं देवहूतिसुरगणयाजि धार्मिको यो गृहस्थः स च निपदति काले दक्षिणाधोपगामि मयि निहितमकामं कर्म तु दक् कपिलतनुरिति त्वं देवहूते न्यगादि दे। सुविदितवेद्यां देवहे देवहूतिं कृतनुदिमनुगृह्य त्वं गतो योगिसिंहैः विमलमतिरधासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थं वर्तसे प्रागुरीच्यां परमु त्वत्पदां भोजभक्तिं सकलभयभिनेत्रीं सर्वकामोभनेत्रीं वदसि खलु दृढं त्वं तद्विद्धूयामयान्मे गुरुपवनपुरेश त्वय्युपाधत्स्व 头顶。